पठितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रत्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतं हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरम् सनन्दनाय सुमहश्चतुराननभाषितं कवचं कामदं दिव्यं सर्वरक्षोनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैकादशवक्त्रस्य धीमतः हनुमत्कवचमन्त्रस्य सनन्तनऋषिस्मृतः प्रसन्नात्मा हनूमांश्च देवतात्र प्रकीर्तिता छन्दोनुष्टुप्समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणशक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थ